तदेव पूजा विधिः। ॐ वन्दे विष्णुं नमामि श्रियमथजभुवं ब्रह्मवायु च वन्दे गायत्रीं भारतीं तामपि गरुडमनन्तं भजे रुद्रदेवम् देवीं वन्दे सुपर्णीमहिपतितयितां वारुणीमप्युमान्ताम् इन्द्रादीन् काममुख्यानपि सकलसुरान् तद्गुरून् मद्गुरूंश्च अहिंसा प्रथमं पुष्पं पुष्पमिन्द्रियनिग्रहः सर्वभूतदया पुष्पं सत्यपुष्पं विशेषतः ज्ञानपुष्पं तपःपुष्पं क्रियापुष्पं तथैव च ध्यानं चैवाष्टमं पुष्पमेभिर्दृश्यति केशवः। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। तथा आचम्य आसनप्राणायामादिकं कृत्वा सर्वाभ्यः तत्त्वदेवताभ्यो नमः, सर्वाभ्यो मातृकादेवताभ्यो नमः। अस्य श्री अष्टाक्षरमहामन्त्रस्य अन्तर्यामी ऋषिः देवी गायत्री छन्दः श्रीपरमात्मा देवता पूजाङ्गत्वेन जपे विनियोगः। क्रुद्धोल्काय हृदयाय नमः, महोल्काय शिरसे स्वाहा, वीरोल्काय शिखायै षट्, द्योल्काय कवचाय हुं, सहस्रोल्काय अस्त्राय फट्। दिग्बन्धः उद्यद्भासत्समाभासश्चिदानन्दैकदेहवान् चक्रशङ्खगदा पद्मधरो ध्येयोऽहमीश्वरः। लक्ष्मीधराभ्यामाष्टिष्टस्वमूर्तिगणमध्यगः ब्रह्मवाजुशिवाहीशवितैश्चक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषु शक्तिमान् मूर्तयोष्टावपिध्येयाश्चक्रशङ्खवरापदैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः बिम्बोऽसि प्रतिबिम्बोऽस्मि तव यद्यपि चान्तरं स्वामिन् निर्दोषमद्दोषं विरेचय नमोऽस्तु ते। ॐ नमो नारायणाय, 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 ॐ नमो नारायणाय। ॐ निरुसीद गणपते गणेश त्वामाहुर्विप्रातमन्त्रवीरान् नरते पुत्रीयते जनारे महामर्कं माधवं चित्रमर्च। गङ्गाद्याः सकलतीर्थाभिमानिदेवताः सन्निहिताः सन्तु गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पूर्वोक्त एवं गुणगणविशेषणविशिष्टायां शुभपुण्यतिथौ माङ्गल्यमूर्तिश्रीं मध्वान्तर्यामिश्री लक्ष्मीनारायणप्रेरणया लक्ष्मीनारायणप्रीत्यर्थम् भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणां भगवतः श्रीलक्ष्मीनारायणस्य प्रसादित्यर्थं पूजात्मकं कर्म करिष्ये। आगमार्थं देवानां गमनार्थं तु रक्षसां गुरुघण्टारवं तत्त्वदेवताह्वानलां प्रसीद तुलसी देवी प्रसीद हरिवल्लभे क्षीरोदमसमोद्भूते तुलसी त्वां नमाम्यहम्। शङ्खपूजां करिष्ये। ॐ सहस्रारपुंसः इति शङ्खं प्रक्षाल्य जलं पूरयित्वा गन्धतुलस्यादिकं निक्षिप्य त्वं पुरा सागरोत्पन्नो विष्णुना विधृतः करे प्रणतः सर्वदैवैश्च पाञ्चजन्यनमोऽस्तु ते। गर्भादेवारिनारीणां विशीर्यन्ते सहस्रधा तव नादेन पाताले पाञ्चजन्यनमोऽस्तु ते। दर्शनादेव शङ्खस्य किं पुनः स्पर्शने कृते विलयं यान्ति पातानि तमः सूर्योदये यथा। हत्वा शङ्खं करे स्पृष्ट्वा मन्त्रेणानेन वैष्णवः स्थापयति गोविन्दं तस्य पुण्यमनन्तकम्। धेनुमुद्रादिकं प्रदर्श्य ॐ नमो नारायणाय। शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदैवतं पृष्ठे प्रजापतिर्वेधा अग्रे गङ्गा सरस्वती
त्रैलोक्येयानि तीर्थानि वासुदेवस्य चाज्ञया शङ्के तिष्ठन्ति विप्रेन्द्र तस्मात् शङ्कं प्रबोधयेत्। ॐ भूर्भुवः स्वः ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतो विवा यस्परेत् पुण्डरीकाक्षं समाप्याभ्यन्तरश्रुतिः इति पूजासाधनानि प्रोक्ष्य स्वयं प्रोक्ष्य पुनर्जलं पूरयित्वा ॐ नमो नारायणाय इति मन्त्रम् 8 वारं जप्त्वा कलशपूजां करिष्ये। कलशद्वये तुलस्यादिकं निक्षिप्य कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मोदे तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्तुताः चक्षुः तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः गङ्गे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। एकपञ्चाशद्वर्णानां चतुर्विंशतिमूर्तयः आत्माद्या वासुदेवाद्या विश्वाद्या मत्स्यकच्छपो कोलो नृसिंहः सवटुर्यामदज्ञरभूद्वहु वासिष्ठयादवो कृष्णा वात्रेयो बुद्ध्यकल्पिनो शिंशुमारश्चेति कला कलशनामकाः अजातिशिंशुमारान्तमूर्तिभ्यो नमः। ॐ नमो नारायणाय भगवन्नागच्छागच्छ श्रीकं सपरिवारम् अजातिक्षतकलासहितं श्रीलक्ष्मीनारायणं कलशमध्ये आवाहयामि सर्वोपचारपूजाः समर्पयामि। कलशः कीर्तिमायुश्च प्रज्ञां मेधां श्रियं भगं योग्यतां पापहानिं च पुण्यवृद्धिं च साधयेत्। पीठपूजां करिष्ये। ॐ परदेवतायै नमः। श्रीगुरुभ्यो नमः। सर्वदेवताभ्यो नमः। सर्वगुरुभ्यो नमः। गरुडाय नमः। वेदव्यासाय नमः। दुर्गायै नमः। सरस्वत्यै नमः। धर्माय नमः। ज्ञानाय नमः। वैराग्याय नमः। ऐश्वर्याय नमः। अधर्माय नमः। अज्ञानाय नमः। अवैराग्याय नमः। अनैश्वर्याय नमः। परमपुरुषाय नमः। आधाररूपिण्यै शक्त्यै नमः। कूर्माय नमः। अनन्ताय नमः। पृथिव्यै नमः। क्षीरसागराय नमः। श्वेतद्वीपाय नमः। महते दिव्यरत्नमण्डपाय नमः। पद्माय नमः। अर्कमण्डलाय नमः। सोममण्डलाय नमः। मन्यमण्डलाय नमः। संसत्त्वाभिमानिन्यै श्रिये नमः। रम्रजोभिमानिन्यै भूम्यै नमः। तमोभिमानिन्यै दुर्गायै नमः। आत्मने नमः। अन्तरात्मने नमः। परमात्मने नमः। ज्ञानात्मने नमः। विमलायै नमः। उत्कर्षिण्यै नमः। ज्ञानायै नमः। क्रियायै नमः। योगायै नमः। पह्वी नमः। सत्यायै नमः। ईशानायै नमः। अनुग्रहायै नमः। भगवतः श्रीलक्ष्मीनारायणस्य योगपीठात्मने श्रीमदनन्ताय नमः। ॐ सहस्राशीर्षा पुरुषः सहस्राक्षः सहस्रापात् प्रभूमिं विश्वतो वृत्वाद्यातिष्ठद्दशाङ्गुलम्। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। आत्मा देवानां भुवानस्य गर्भो यथा वशं चारति देव एषः घोषा इदस्य शृण्विरे नरूपं तस्मै वाताय अभिषा आविधेम। प्रसीद भगवन् आगच्छ भगवन्तं सश्रीकं सपरिवारं श्रीलक्ष्मीनारायणं मम हृत्कमलात् प्रतिमायाम् आवाहयामि। स्वागतं। स्थिरो भव। आवाहितो भव। संस्थापितो भव। सन्निहितो भव। सन्निरुद्धो भव। सम्मुखो भव। अवगुम्फितो भव। सुप्रसन्नो भव। प्रसीद प्रसीद। सर्वाभ्यः तत्तदेव। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ प्राणापानव्यानो दानसमानाय नमः। ॐ प्राणापानव्यानो दानसमानाय नमः। ॐ प्राणापानव्यानो दानसमानाय।
ओम ह्रीं नमः शिवाय ओम ह्रीं नमः शिवाय ओम ह्रीं नमः शिवाय ओम ह्रीं नमः शिवाय ओम ह्रीं ओम गंगणपतये नमः ओम गंगणपतये नमः ओम गंगणपतये नमः ओम गंगणपतये कामरूपिणे महाबलाय नागार्विजयन्तराय स्वाहा भ्यो नमः सर्वाभ्यो मातृकादेवताभ्यो नमः अष्टाक्षरं जपस्वान् ॐ नमो नारायणाय ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् भो स्वामिन् जगतां नाथ यावत् पूजावसानकं तावत् सम्प्रीतिभावेन बिम्बेऽस्मिन् संस्थितो भव ॐ नमो नारायणाय अर्घ्यं समर्पयामि आद्यं समर्पयामि आचमनं समर्पयामि मधुपर्कं समर्पयामि पुनराचमनं समर्पयामि स्नानं करिष्ये सूक्तादिना स्नानं कृत्वा विश्वतो वृत्ताद्यातिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् तथामृतत्वश्चेषा नो दुदन्येनातिरोहाति चेतावाहनस्य महिमातोऽध्यायां च पूरुषः पादोऽस्य विश्वाभूतानित्यपादस्यानुसन्धिः त्रिपादोऽर्धवति पुरुषः पादोऽस्येहाभावः पुनः ततो विष्माङ्गप्रामस्ताशनामशमे अपि तस्माद्विराजायत विराजो अभिपूरुषः सजातो हत्यारित्यतपश्चाद्यो निमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतं वद सन्तो अस्यापि राज्यं ग्रीष्मैश्वरद्भविः संयज्ञं बर्हिः प्रोक्षं पुरुषं जातमद्गतः तेना देवा आयजन्तसाध्यायिषायस्तये तस्माद्विज्ञात् सर्वभूतसम्भृतं बृहदाज्यं पशूंस्तांश्चक्रे वायुव्याः नारण्यान् ग्राम्यास्तये तस्माद्विज्ञात् सर्वभूतरजस्सामानि विद्यते छन्दां विद्यते तस्मादजायत तस्मादश्वा अजायन्त तेजो गावो हविद्मिरे तस्माज्जाता आजावयाः यत्पुरुषं यदा दुःखतिदाव्याकल्पयन् मुखं किमस्य को बाहो गावो लोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः गुरु ततस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनासो जातश्चक्षुः सूर्यो अजायत मुखान्द्रश्चाग्निष्टप्राणाद्वायुराजायत आभ्या आसीदन्तरिक्षं शीर्ष्णोद्योः समावर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा आलोकान् आकल्पयन् सप्तास्यासन् परिधयस्तसमिधः कृताः देवा यद्यज्ञं तन्वाना अभक्तं पुरुषं पशुं यज्ञेनायज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्तगन्धयत्र पूर्वे आभ्यास्तन्ति देवाः स्नानं समर्पयामि वस्त्रं समर्पयामि विभूषणं समर्पयामि उपवीतं समर्पयामि गन्धं समर्पयामि पुष्पाणि समर्पयामि स्तोत्रैः नामपूजादिकं कृत्वा आवरणपूजां करिष्ये ॐ परमपुरुषाय नमः लक्ष्मी नमः धरायै नमः वृद्धोल्काय नमः महोल्काय नमः वीरोल्काय नमः द्योल्काय नमः सहस्रोल्काय नमः प्रथमावरणपूजां समर्पयामि वासुदेवाय नमः मायायै नमः संकर्षणाय नमः जयायै नमः प्रद्युम्नाय नमः
कृत्ये नमः अनिरुद्धाय नमः शान्ति नमः विश्वाय नमः तैजसाय नमः प्राज्ञाय नमः तुर्याय नमः द्वितीयावर्णपूजां समर्पयामि केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः तृतीयावरणपूजां समर्पयामि शङ्करजनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः स्वच्छावरणपूजां समर्पयामि मत्स्याय नमः कूर्माय नमः वराहाय नमः नरसिंहाय नमः वामनाय नमः परशुरामाय नमः रामाय नमः कृष्णाय नमः बुद्धाय नमः कल्किने नमः अनन्ताय नमः विश्वरूपाय नमः पञ्चमावरणपूजां समर्पयामि अनन्ताय नमः ब्रह्मणे नमः वायवे नमः ईशानाय नमः गरुडाय नमः वारुण्यै नमः गायत्र्यै नमः भारत्यै नमः गिरिजायै नमः सौकर्ण्यै नमः षष्ठावरणपूजां समर्पयामि इन्द्राय नमः अग्नये नमः यमाय नमः निरतये नमः वरुणाय नमः वायवे नमः सोमाय नमः ईशानाय नमः अनन्ताय नमः ब्रह्मणे नमः सप्तमावरणपूजां समर्पयामि तद्दीपः वनस्पतिरसोत्पन्नो गन्धः ॐ जातवेदसे सुतवामसो मामराति यतो निदाः दिवेदाः सनःपर्षदुर्गाणि विश्वानावै वसन्तं दुरितात्यग्निः तामग्निवरुणां तमसा ज्वलन्तीं वैरोचनीं कर्मफलजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति भृतदुर्गाणि विश्वा कोष्ठवृत्ति बहुलान् उर्वी भवादोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्य दन्दनावादुरितादिपुरुषि अग्ने अत्रिवन्नवसागुणानो ओस्माकं बोद्धविता तनूनां पृतनादिदगं सहमानमुग्रमग्निगं हुवें परमाहृतस्थात् सनः पर्षदति दुर्गान् विश्वाक्षामद्देवो अधिदुरितात्यग्निः ॐ ह्रीं दुर्गायै नमः ॐ ह्रीं दुर्गायै नमः ॐ ह्रीं दुर्गायै नमः सर्वोपचारपूजाः समर्पयामि ॐ बडित्था तद्बभोजेदाय दर्शनं देवस्य वर्गस्सः सोयतोजनि यदेव भगवरा ते साधा ते मतिर्दसधेना अनयन्तसुताः वृक्षोपवितुमानित्य आचार्ये द्वितीयमा सप्तशीवाशमातृशं तृतीयामस्तवृषभस्य दोहसेदशप्रमतिं जनयन्तयोषाणः निर्यदीं बुद्धान्माहिषस्य वर्पास ईशाना षष्ठवासाक्रन्ता सूरयाः यदि मदप्रतिभो मद्वा आदवे गुहासन्तं मातरिष्वा आमतायुतिं प्रयत्पृतः पादमान्येते पर्यापृक्षुतो विरुदोदं सूरो हरिम् उभा यदशिजन्मादादिद्विष्टो अभवद्गुणाशीः आदीन् मातृराभिषद्यां स्वाशुचिरं समानौर्व्या विवाहवृतिम् अनुयत्पूर्वा अरुहत्सनदुर्व्यासेष्टवारासुदावदे बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनूमस्मरणाद्वैत हनूमते नमः सर्वोपचारपूजां समर्पयामि ॐ सद्यो जातं प्रपद्यामि सद्यो जातावे नमो नमः भवे भवेनादिभवे भवस्त्मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् ॐ शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय सदाशिवरुद्राय नमः सर्वोपचारपूजाः समर्पयामि ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि
त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं व्रतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवदोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाभिधेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वस्तिष्ठते सर्वं जगदं त्वयि लयमेष्यते सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः पुञ्जत्वारिव आत्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधाराजितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वरुणादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रहितं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् अकारः पूर्वलोकम् अकारो मध्यमलोकम् अनुस्वारश्चान्तिलोकम् बिन्दुरुत्तरलोकम् नारस्सन्धानं संहिता सन्धिः सैषा गणेशविद्यागणकर्षिः अचिद्गायत्री छन्दः गणधर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं तदञ्चवृतं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धावलिप्ताङ्गपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं चट्टारुपदये वृषात्रम् एवं ध्यायति योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीव्रतमूर्तये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः सर्वोपचारपूजाः समर्पयामि ॐ सर्पाय नमः अनन्ताय नमः शेषाय नमः कपिलाय नमः कालिकाय नमः शङ्खपालाय नमः भूतलाय नमः वासुकये नमः नमो सर्पेभ्यो एके च पृथिवीमनो ये अन्तरिक्षे दिवतेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वासोरिसरश्मिषो येषाम् अप्सु तत्कृन्तेभ्यः सर्पेभ्यो नमः या ईशवो या दुधाना नाभे वावनप्रीगुम्भनो ये वामटे ऋषे रषे तेभ्यः सर्पेभ्यो नमः नागाधिपतये नमः सुश्रीकाय सपरिवाराय सर्वालङ्कारविहिताय श्री लक्ष्मीनारायणाय नमः कृष्णाष्टोत्तरशतनामस्तोत्रैः वा विष्णुसहस्रनामैः समभ्यर्च्य उत्तमः आद्येयः सर्वदेवानां सोऽयं प्रतिगृह्यताम् रूपम् आग्रापयामि ज्योतिष्ठिप्रत्यतेजस्तदेवानां तद्वन्द्वयः प्रभाकरो महातेजापि सोऽयं प्रतिगृह्यताम् दीपं दर्शयामि मण्डलोपरि नैवेद्यं निवेदयेत् ॐ भूर्भुवस्सः सत्यं वर्तेन परिषिञ्चामि अन्तश्चरति भूतेषु गुहायां सर्वतोमुखः त्वं विष्णुस्त्वं वषट्कारः त्वं विष्णुः पुरुषः परः तस्वीकाय सपरिवाराय श्रीलक्ष्मीनारायणाय नैवेद्यं समर्पयामि अमृतोपस्तरणमसि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ देवेभ्यः स्वाहा ॐ नमो नारायणाय इत्यादि मन्त्रान् जप्त्वा अमृतापिधानमसि उत्तरापोषणं समर्पयामि मण्डूकं समर्पयामि हस्तप्रक्षालं समर्पयामि शुद्धाचमनं समर्पयामि लम्बताम्बूलं समर्पयामि नैवेद्यं विसर्जयामि आराधनं करिष्ये ॐ जयत्यजोखण्डगुणोरुमण्ड पूजा तत्सदोदितो ज्ञानमरीचिमाली स्वसस्तहार्दोत्तमो निहन्ता व्यासावतारो हरिनाथभास्करः जयति हरिलक्ष्मी च सर्वदेवीकवन्द्या
ममाद्यायासश्रं समापृच्छिदेवाः मङ्गलनीराजनं समर्पयामि राजाधिराजाय प्रसख्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि छत्रं समर्पयामि कामरं समर्पयामि दर्पणं समर्पयामि वेदनं समर्पयामि पादुके समर्पयामि गीतं समर्पयामि नृत्यं समर्पयामि वादित्राणि समर्पयामि समस्तराजोपचारपूजाः समर्पयामि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यात्नामोक्त्या तपो यज्ञक्रियादिषु नूनं सम्पूर्णतां यान्ति सद्यो वन्देकमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्कृतं त्वमया देव परिपूर्णं ततस्तुते कायेन वाचा मनसेन्द्रियैर्वा विद्यात्मना वा अनुकृतस्वभावं करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अनेन मया कृतेन श्रीलक्ष्मीनारायणपूजाकर्मणा मध्वान्तर्गत श्रीलक्ष्मीनारायणः प्रीयताम् श्रीकृष्णार्पणमस्तु अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः नारायणाय नमः ओम स्वसिहित भगवन् आगच्छ भगवन्तं सुश्रीकं सपरिवारं श्रीलक्ष्मीनारायणं हृत्कमले प्रवाहयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवान् त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष जनार्दन आकाशात् पतितं शौर्यं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति ॐ तत्सत् अभिवादये हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वामृथमध्यां हस्तिनादप्रबोधिनीम् ज्वलन्तीं दृप्तान् दर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममागोदिं वाचः सत्यमशीमहि कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपः सुजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं
सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वा इन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि